अभिवादये, अहमस्मि गवीषद् द्विवेदी। यत्र भवतां स्वागतम् एतस्मिन् DD न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखवार्ताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य कृषकेभ्यः समारभेत प्रमुखयोजनाद्वयम्। प्रधानमन्त्री धनधान्य योजना अथ दलहन आत्मनिर्भरता इति अभियानेन उत्पादने भवेत् अभिवृद्धिः। कृषकैः सह संवादमपि कुर्यात् प्रधानमन्त्री। बिहार निर्वाचनक्रमम् आलक्ष्य नवदिल्ल्याम् अद्य भाजपेति दलेन केन्द्रीयगणस्य उपवेशनमस्ति आकारितम्। प्रत्याशिनां नामसु भवेत् तत्र चर्चा। LJP इत्येतत् दलमपि संसदीयमण्डलेन सह कुर्यात् मन्थनम्। संयुक्तराज्य अमेरिका चीन इत्यनयोः मिथः पुनः आरब्धं वाणिज्ययुद्धम्। ट्रम्प इत्यसौ नवंबर मासस्य प्रथमदिनाङ्कतः चीनदेशे प्रतिशतं वाणिज्यिककरं स्थापयेत्। सहैव महत्त्वपूर्णतन्त्रांशां निर्यातनियन्त्रणपरा अपि अस्ति उद्घोषणा। फ्रांस देशे राजनीतिकसङ्कटान् समीकर्तुं मैक्रोन् इत्यनेन लेकोर्नु इत्येषः पुनः प्रधानमन्त्री कृतः। अतिवादिनः, वामपन्थिनः, दक्षिणपन्थिनः च एतेन निर्णयेन सन्ति रुष्टाः। वेस्ट इण्डीज़ दलं विरुध्य द्वितीयनिकषस्पर्धायाः प्रथमे दिने भारतेन स्तोभद्वयहानौ निर्मिताः 18,300 धावनाङ्काः। शतकद्वयपूर्तिक्रमे अग्रेसरः यशस्वी जायसवालः। सम्प्रति वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी देशस्य कृषकेभ्यः अद्य उपायनद्वयं प्रदद्यात्। ऐषमः अर्थसङ्कल्पनापत्रके घोषितायाः प्रधानमन्त्री धनधान्ययोजनायाः शुभारम्भः अद्य प्रभृति भवेत्। एतदन्तर्गतं कृषिदृशा पृष्ठीभूतान् देशस्य 100 जनपदान् लक्ष्यीकृत्य तत्र कृषिसम्बद्धाः विविधसहायताः प्रापयिष्यन्ते, येन ते जनपदाः अपि कृषिक्षेत्रे अग्रणीभूमिकां प्रतिपादयेयुः। एतेन सहैव प्रधानमन्त्री मोदी दलहन इत्येतस्मिन् उत्पादक्षेत्रे देशम् आत्मनिर्भरं कर्तुं दलहन आत्मनिर्भरता इति योजनां प्रवर्तेत। लोकनायक जयप्रकाश नारायणवर्यस्य जयन्त्यवसरे प्रधानमन्त्री नरेन्द्र मोदी अनयोः द्वयोः योजनयोः समारम्भं कृत्वा अन्नदातृकृषकान् दृढान् कुरुते इत्यस्ति विशेषः। बिहार निर्वाचनम् आलक्ष्य नवदिल्ल्याम् अद्य भाजपेति दलेन केन्द्रीयगणस्य उपवेशनम् आकारितमस्ति। प्रत्याशिनां नामसु तत्र गणे चर्चा भवेत्। सहैव LJP इत्येतत् दलमपि संसदीयमण्डलेन सह मन्थनं कुर्यात्। राष्ट्रपतिपदासीना द्रौपदी मुर्मुवर्या नवमदिनाङ्कादारभ्य अद्य यावत् गुजरातराज्यस्य यात्रायामस्ति। स्वकीययात्राक्रमे राष्ट्रपतिः गुजरातराज्यस्य सासनगिरस्थले जनजातीयसमुदायस्य जनैः समं संवादं समाचरितवती। अनया तत्र कथितं यत् देशः सततम् अग्रे संवर्धमानः अस्ति। अस्यां च दिशि आदिवासीसमुदायाः अपि समृद्धाः भवन्ति। तावत् यात्रायाः अन्तिमे चरणे राष्ट्रपतिवर्या अद्य द्वारकाधीशमन्दिरे दर्शनं पूजनं च कुर्यात्। अथ अहमदाबादस्थितस्य गुजरातविद्यापीठस्य 71तमे दीक्षान्तसमारोहे अपि सम्मिलिता भवेत्। केन्द्रीय गृह सहकारिता मंत्री अमित शाहः लेखकस्य नरेन्द्र मोहनस्य जयन्त्यवसरे तदीयस्मृतौ आयोजिते जागरण साहित्य सृजन सम्मान समारोहे मुख्य अतिथिरूपेण सम्मिलितः जातः। एतस्मिन् अवसरे असौ जागरण साहित्य सृजन सम्माननाय चितेभ्यः प्रत्येकं लेखकेभ्यः 11 लक्षरूप्यकैः अथ स्मृतिचिह्नैः च सम्मानितवान्। कार्यक्रमे केन्द्रीय मंत्री उक्तवान्, हिंदी है हम एतत् केवलं वाक्यमात्रं न अपितु सहस्रवर्ष प्राचीनेन सांस्कृतिकरिक्थेन सह अस्माकं योजनमस्ति। केन्द्रीय मंत्री अमित शाहः तत्रैव मतदातृसूचिगतं गहन पुनरीक्षणक्रममालक्ष्य विपक्षिदलानि अपि तर्जितवान्। असौ विज्ञापितवान् यत् SIR इति गहन पुनरीक्षणक्रमः प्रथमवारं नैव जायमानः अस्ति।
देशे निष्पक्षनिर्वाचनानाम् आयोजनक्रमे मतदातृसूचेः परिष्करणं निर्वाचनायोगस्य दायित्वं भवति वस्तुतः। रक्षामंत्री राजनाथ सिंहः ऑस्ट्रेलिया देशस्य सहायकरक्षामन्त्रिणा पीटर खलील इत्यमुना समं द्विपक्षस्तरीयम् उपवेशनं समनुष्ठितवान्। उपवेशनस्य अनन्तरं रक्षामंत्री राजनाथ सिंहः निरूपितवान् यत् भारत ऑस्ट्रेलिया देशयोः मिथः सहभागिता इतोपि प्रबला भवेत्, या हि संयुक्तानुसन्धान विकास नवाचार सर्जनोत्पादनादिषु विषयेषु निर्धारिता स्यात्। एतन्मध्ये राजनाथसिंहः अवदत् यत् भारतं संरचनात्मकपरिष्काराणां विशेषरूपेण च विनिर्माणक्षेत्रे परिवर्तनकारी पथे अस्ति। भारतं तावत् विश्वस्तरे चतुर्थबृहत्तमार्थव्यवस्थात्वेन प्रतिष्ठितं जातम् अस्ति। रक्षामंत्री राजनाथसिंहः ऑस्ट्रेलिया देशस्थे सिडनी नगरे भारतीयसमुदायस्य जनान् सम्बोधितवान्। एतस्मिन् कार्यक्रमे रक्षामंत्री उक्तवान् यत् विगतेषु 12 वर्षेषु वैश्विकपटले भारतस्य मानम् अभिवृद्धमस्ति। असौ कथितवान् यत् अद्यत्वे अन्ताराष्ट्रिये कस्मिंश्चिदपि मञ्चे यदा भारतं वदति तदा समग्रमपि विश्वं सावधानतया शृणोति। एतस्मिन्नेव क्रमे भारतस्य अर्थव्यवस्थागतानि कीर्तिमानानि अपि असौ तत्र उदाहृतवान्। अफगानिस्तान देशस्य विदेशमन्त्री मावलवी अमीर खान मुत्ताकी इत्यसौ भारतयात्रायामस्ति। स्वप्रवासावधौ अमीर खान मुत्ताकी इत्यसौ भारतीयेन विदेशमन्त्रिणा एस जयशंकरेण मिलितवान्। एतस्मिन् क्रमे भारतेन तावत् भूकंपप्रभाविताय अफगानिस्तान देशाय प्रवर्तमाने मानवीय सहायताक्रमे अतिरिक्त खाद्य आपूर्तिः कृता अस्ति। विदेशमन्त्रालयस्य प्रवक्ता रणधीर जायसवालः अफगानिस्तान देशं प्रति प्रेषितानां सहायता सामग्रीणां चित्राणि जनसञ्चारमाध्यमेषु प्रकाशितवान्। राष्ट्रीयाभिलेखागारेण दिल्लीस्थिते डॉक्टर अम्बेडकरान्ताराष्ट्रियकेन्द्रे ऐषमः सुशासनाभिलेखप्रदर्शनी आयोजिता। एतस्यां प्रदर्शन्यां विभिन्नमन्त्रालयानाम् ऐतिहासिकप्रतिवेदनानि तत्र प्रदर्शितानि। एतेन सहैव पूर्वराष्ट्रपतेः एपीजे अब्दुल कलाम वर्यस्य मिसाइल मैन इत्यतः राष्ट्रपतिं यावत् जीवनयात्रा तत्र प्रदर्शिता। पूर्वप्रधानमन्त्रिणः च अटल बिहारी वाजपेयी वर्यस्य जीवनयात्रा सम्बद्धानि प्रतिवेदनानि अपि तत्र प्रदर्शितं गतानि। केन्द्रीय संस्कृति पर्यटन मंत्री गजेन्द्र सिंह शेखावतः प्रदर्शनीम् एताम् उद्घाटितवान्। असौ तत्र कथितवान् अधुना देशः परिवर्तनदिशि अग्रसरत्वं भजते। एतदवधौ च एतादृशी प्रदर्शिनी अत्यन्तं महत्त्वपूर्णा अस्ति इति। एक राष्ट्र की प्रगति उसके अभिलेखों में संचित अनुभवों, विभिन्न लिए गए निर्णयों के प्रभाव, उनकी उत्पादकता या उनके योगदान और उनके द्वारा रची गई स्मृतियों के आधार पर होती है। जब हम सुशासन की बात करते हैं तो सुशासन केवल प्रशासनिक दक्षता की बात करना मात्र नहीं होता, अपितु हम एक ऐसी शासन व्यवस्था की बात करते हैं जो शासन व्यवस्था जनहितकारी हो, पारदर्शी हो, उत्तरदायी हो और सहभागिता आधारित होने के साथ साथ में निष्पक्ष भी हो। एक राष्ट्र की प्रगति दीपावल्याः पावने अवसरे भगवतः श्रीरामस्य जन्मस्थल्यां पवित्रायाम् अयोध्यानगर्याम् ऐषमः दीपोत्सवम् अभिलक्ष्य सज्जताः द्रुतगत्या विधीयमानाः सन्ति। अवधातव्यमस्ति यत् अक्टोबर मासस्य 19 दिनाङ्कात् अयोध्यानगर्यां भव्यः दिव्यः च दीपोत्सवः आयोजयिष्यति। तावत् ऐषमः दीपोत्सवे 28 लक्षसङ्ख्याकाः दीपाः प्रज्वालिताः भविष्यन्ति इति लक्ष्यं निर्धारितमस्ति। विगतवर्षस्य अपेक्षया एषा संख्या अधिका इति अवधानविशेषः। निर्धारितदीपेषु 26 लक्षसङ्ख्याकाः दीपाः सरयूतटे अथ राम की पैड़ी इत्यत्र प्रज्वालिताः भविष्यन्ति। तावत् अवशिष्टैः दीपैः अयोध्यानगर्याः मन्दिराणि, मार्गाः, गृहाणि च दीपमयानि करिष्यन्ते इति।
सुप्रसिद्धः नोबेल् शान्तिपुरस्कारः समुद्घोषितः। अयं पुरस्कारः वेनेजुएला देशस्य मारिया कोरिना मचाडो इत्येतस्यै प्रदास्यते। मचाडो इत्येतस्याः नाम प्रस्तावे नोबेल् पुरस्कारसमितिः संसूचितवती यत् अस्माभिः सर्वदैव वीरेभ्यः सम्माननं कृतमस्ति। नोबेल् पुरस्कारसमितिः इतोपि कथितवती यत् मचाडो इत्येषा वेनेजुएला देशस्य लोकतन्त्रे भविष्यार्थं तादृशी आशा प्रकटिता यत्र नागरिकाणां मूलाधिकाराः सुरक्षिताः भवेयुः इति। फ्रांस् देशस्य राष्ट्रपतिः इमानुएल् मैक्रोन् इत्येषः ह्यः सेबेस्टियन् लेकोर्नु इत्येतस्य प्रधानमन्त्रिपदात् त्यागपत्रानन्तरं लेकोर्नु इत्येतं पुनः नियुक्तवान्। अनेन हि पदक्षेपेण राष्ट्रपतेः केचन च राजनीतिकविरोधिनः रुष्टाः अभवन्, अथ ते नवं प्रशासनं शासनात् बहिः कर्तुं सङ्कल्पं स्वीकृतवन्तः। संयुक्तराज्य अमेरिका चीन इत्यनयोः मिथः वाणिज्यिकयुद्धं पुनः आरब्धमस्ति। तावत् ट्रम्प इत्यसौ नवम्बर मासस्य प्रथमदिनाङ्कतः चीनदेशे प्रतिशतं शतमितं वाणिज्यिककरं स्थापयितुं घोषणां कृतवान्। सहैव महत्त्वपूर्णतन्त्रांशाणां निर्याते अपि नियन्त्रणं भवेत् इत्यपि तेन घोषणा कृता अस्ति। वेस्ट इण्डीज़ दलं विरुध्य द्वितीयनिकषस्पर्धायाः प्रथमे दिने भारतेन स्तोभद्वयहानौ 18,300 धावनाङ्काः समर्जिताः। तावत् क्रीडकः यशस्वी जायसवालः शतकद्वयपूर्तिक्रमे अग्रेसरः अस्ति। एतत् हि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन्मङ्गलं भूयात्।